नमः पार्वतीपतये हर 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 महादेव। सद्गुरुनाथ महाराज की जय। हस्ते जलमादाय ओम नेत्रयोदकोपस्पर्शः उमपित्रा पवित्रो वा सर्वावस्थांगतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सवायाभ्यन्तरशुचिः सर्वं शुचिः यजमानभाले माङ्गल्यतिलककरणं हरिः ओम मा स्वस्ति न इन्द्रो वृद्धसरवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु आचमनम्। ड्रिंक वाटर 3 times। ओम केशवाय नमः स्वाहा ओम नारायणाय नमः स्वाहा ओम माधवाय नमः स्वाहा ओम गोविंदाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः ओम शंकर्षणाय नमः ओम वासुदेवाय नमः ओम प्रद्युम्नाय नमः ओम अनिरुद्धाय नमः ओम पुरुषोत्तमाय नमः ओम अधोक्षजनः ओम तपः ओम सत्यम ओम आपो ज्योतिरसोमृतं ब्रह्म भूर्भुवस्वरोम सर्वारिष्ट सर्वोपद्रव शांत्यर्थम शांति सूक्तपाठः। Close your eyes and meditate Lord Lalitambica. हरिः ओम जज्जाग्रतो दूरमुदैति दैवन्तादु सुपतसियाताथै वैति दूरङ्गमञ्ज्योतिखाञ्ज्योतिरेकन् तन्मे मनः शिवसङ्कल्पमस्तु जेन कर्माण्यपसो मानि क्षीणो जज्ञे कृण्वन्ति विदथे कुधीराः जदपूर्वं जक्षामन्ताः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भाविकीयत परिगृहीतममृतेन सर्वं जेन यज्ञस्तायते सप्ताहोता तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु जस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जस्मिन् ऋचाः सामजजुगुंखि जस्मिन् प्रतिष्ठितारथनाभाविवाराः जस्म्योश्चित्तज्ञो सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरसवानिव जन्मानुखियान्ने नीयतेभिशुभिर्वाजिन इव हृतप्रतिष्ठं जादाजिरञ्जाविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु जतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पाशुभ्यः ओम शांति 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 सुशांतिर्भवतु सर्वारिष्ट सर्वोपद्रव शांतिरस्तु। ओम लक्ष्मीनारायणाभ्यां नमः ओम उमामहेश्वराभ्यां नमः ओम वाणी हिरण्यगर्भाभ्यां नमः ओम सचीपुरन्तराभ्यां नमः ओम माता पितृचरणकमलेभ्यो नमः ओम इष्टदेवताभ्यो नमः ओम कुलदेवताभ्यो नमः ओम ग्रामदेवताभ्यो नमः ओम स्थानदेवताभ्यो नमः ओम वास्तुदेवताभ्यो नमः ओम गुरुभ्यो नमः ओम सर्वेभ्यो देवेभ्यो नमो नमः ओम सर्वेभ्यो ब्राह्मणेभ्यो नमो नमः ओम श्री सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः ओम एतत्कर्म प्रधान देवता भगवती श्री ललितांबिकायै नमः
यजमानः रिपीट आफ्टर मी पुण्यम पुण्याहम दीर्घम आयुः अस्तु इति भवन्तः ब्रुवन्तु। पुण्यम पुण्याहम दीर्घमायुस्तु निर्विघ्नमस्तु सुमुखश्चैकदन्तश्च कपिलो गजकर्णकानि नामानि आपडेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सङ्कटेश्चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो या सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषामृतेस्थो भगवान् मङ्गलायतनं हरि। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदेन्तेऽङ्गृगं स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः। येषामिन्दीवरस्यामो हृदयस्थो जनार्दन। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनोदरा तत्र श्रीविजयो भूतिर्धुर्वानीतिर्मतिर्मम। सर्वेष्वारम्भकार्येषु त्रयस्त्रीभुवनेश्वराः देवादि ना सिद्धिं ब्रह्मेशान जनार्दन। विनायकं गुरुं भानुं ब्रह्म विष्णुमहेश्वरान् सरस्वतीं प्रणम्यादौ सर्वकार्यार्थसिद्धये। विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गंगां भवानी मणिकर्णिकां साक्षातञ्जलमादाय। ओम तिथिर्विष्णुस्तथा वारो नक्षत्रं विष्णुरेव च योगस्य करणं विष्णुं सर्वं विष्णुमयं जगत्। सत्सु एवं ग्रहगणगुणविशेषेण विशिष्टायां बेलायां शुभपुण्यतिथौ यजमानस्य नाम गोत्रोच्चारः। रिपीट योर नेम एंड रिपीट आफ्टर मी। कश्यप गोत्र उत्पन्नः अहं मम आत्मनः श्रुति स्मृति पुराण उक्त पुण्य फल प्राप्ति अर्थम सकल मन ईप्सित कामना सम सिद्धि अर्थम ज्ञात अज्ञात कायिक वाचिक मानसिक सांसर्गिक सकल पाप निवृत्ति पूर्वकम भगवती श्री ललिता अंबिका कृपा आशीर्वाद प्राप्ति अर्थम तथा श्री सद्गुरोः कृपा प्राप्ति अर्थम श्री ललिता अंबिका प्रीति अर्थम तथा परिवार देवता प्रीति अर्थम अस्मिन् शरदीय नवरात्र महोत्सवे अंगभूते अद्य अहम श्री ललिता अंबिका पूजन पूर्वकम अर्चनम करिष्ये। तत्रादौ निर्विघ्नता सिद्ध्यर्थं गणपतेः स्मरणं करिष्ये। Now meditate Lord Ganesha. हरिः ओम गणानां त्वा गणपतिग्ं हवामहे प्रियाणां त्वा प्रियपतिग्ं हवामहे निधीनां त्वा निधिपतिग्ं हवामहे वसो मम
आहमजानि गर्भधमा त्वमजासि गर्भधम्मा। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ॐ भूर्भुवस्सुवः श्री सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। ध्यानार्थे गन्धाक्षतपुष्पाणि समर्पयामि। Offer flower and do namaskar. Lalitambica dhyanam. Now meditate Lord Lalitambica. Harihi Om Ma Ambe Ambike Balike Namanayati Kashana Sasatiya Svakaha Subhadrikam Kampilabasinim Ma. Om Ya Shri Swayam Sukritinam Bhavane Sulakshmi Papatmanam Kritadhiyam Hridayeshu Buddhi Shraddha Satam Kulajana Pravassilajjam Tam Tvam Natasma Paripalaya Devi Vishwam. Om Bhurvasva Bhagavati Sri Lalitambikaye Namaha. Dhyanarthe Gandhakshatapushpani Samarpayami. Offer flower and do namaskar. Can you open that? You remove that cloth. Om Bhagavati Sri Lalitambikaye Namaha. Archan Dravyaya Namaha. Sri Gandhakshatapushpani Samarpayami. Prarthana Purvakam Namaskaromi. Put it on top. You can put it there. On top. Open the top. Archanam Samarabheta. Sadgurunath Maharaj ki jai. I'd like to first take the opportunity to welcome Ganapati Kailasnathanji amongst us on the second last night of our Lalita. He's our original priest here in the United States. We met back in New Delhi in 1984 when he was young and I was young. I don't remember, but he remembers. And since he moved to the United States, I think in 1989, we met again near Umesh's house in Corona, in Queens. And so every year, when we lived in Pine Bush, he came and performed many of these ceremonies, many of these fire ceremonies. For those of you from these days will remember him, he just looks a little bit older, wiser maybe, mature. So it's a surprise to have him here, as is all the Kendall Park people, all on the same night, as if from the same town they all woke up on the same day and decided to show up here. So we'll sing the Lalita now, and after Lalita, Kailasnathanji will sing to the Devi, Meda Suktam Ityadiyam, and then he'll sing also the Dhoop, Deep, Naivedya Mantram, and then Chitra Nakshatram for the Aarti, and then Karpura Pushpanjali. So all the after Lalita will be handled by Kailasnathanji today. So we'll begin with the Lalita. Shuklam Baladaram Vishnam Shashivaranam Chaturbhujam Prasannavadanam Dhyayet Sarva Vigno Pashantaye. Om Asya Shri Lalitasahasranamavalih Mahamantrasya Vashanyadi Vagdevata Rishayaha Anushtup Chandaha Shri Lalita Parameshwari Devata Aim Shri Madhavad Bhavakute Dibijam Klim Madhya Kute Shaktihi Sauho Shakti Kute Kilakam Mula Prakriti Dhyanam Shri Lalita Mahatripura Sundari Prasada Siddhidwala Chintita Balavaptyarte Jape Vinyogaha Aim Angushtabhyam Namaha Klim Tarjanibhyam Namaha Sauho Madhyamabhyam Namaha Aim Anamikabhyam Namaha Klim Kanishtikabhyam Namaha Sauho Kaladalakala Pushtabhyam Namaha Aim Hridayaya Namaha Klim Shirase Swaha Sauhu Shikhaye Vashat Kavachaya Hom Klim Nektatrayaya Vashat Sauhu Asraya Bhat Bhul Bhuvasvaromiti Dikbandaha Dhyanam Sindhuraruna Vigraham Trinayanam Manikya Maule Spurat
तारानायकशेखरां स्मितमुखीं आपीनवक्षोरुहां पाणिभ्यामलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिकाम् अरुणां करुणातरङ्गिताक्षिं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिविरावतां मयूखैरहमिति एव विभावये भवानीं ध्यायेत् पद्मासनस्तां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसत् हेमपद्माम्बराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुधनुतां सर्वसम्पां समन्दहसितेक्षणां सशदचापपाशाङ्कुशाम् अशेषजनमोहिनीमरुणमाल्यभूषाम्बरां जपाकुसुमभासुरां जपविधौ स्मरेदम्बिकाम् लं रजितत्वात्मिकाय श्रीललिताम्बिकाय गन्धं परिकल्पयामि अमाकाशत्वात्मिकाय श्रीललिताम्बिकाय पुष्पाणि समर्पयामि यं वायुतत्वात्मिकाय श्रीललिताम्बिकाय धूपमाघ्रापयामि रम्मणितत्वात्मिकाय श्रीललिताम्बिकाय दीपं दर्शयामि वममृतत्वात्मिकाय श्रीललिताम्बिकाय अमृतं महानैवेद्यं निवेदयामि संसर्गतत्वात्मिकाय श्रीललिताम्बिकाय सर्वोपचार पूजां समर्पयामि। ॐ श्रीमात्रे नमः। ॐ श्रीमहाराज्ञै नमः। ॐ श्रीमत्सिंहासनेश्वर्यै नमः। ॐ चिदग्निकुण्डसम्भूतायै नमः। ॐ देवकार्यसमुद्यतायै नमः। ॐ उद्यद्भानुसहस्राभायै नमः। ॐ चतुर्बाहुसमन्वितायै नमः। ॐ रागस्वरूपपाशाढ्यायै नमः। ॐ क्रोधाकाराङ्कुशोज्ज्वलायै नमः। ॐ मनोरूपेक्षुकोदण्डायै नमः। ॐ पञ्चतन्मात्रसायकायै नमः। ॐ निजारूढप्रभापुरमज्जद्ब्रह्माण्डमण्डलायै नमः। ॐ चम्पकाशोकपुन्नागसौगन्धिकलसत्कचायै नमः। ॐ कुलविन्दमणिश्रेणिकनत्कोटिरमण्डितायै नमः। ॐ अष्टमी चन्द्रविभ्राजदलिकस्थलशोभितायै मुखचन्द्रकमलकावग्राविशेषिकायै नमः। ॐ वदनस्मरमाङ्गल्यघृतोरणचिल्लिकायै नमः। ॐ वक्त्रलक्ष्मीपरिवाहचलनमीनावलोचनायै नमः। ॐ नवचम्पकपुष्पावनासादण्डविराजितायै नमः। ॐ ताराकान्तितिरस्कारिदासाभरणवासुरायै नमः। ॐ कदम्बमञ्जरीकृतकर्णपूरमणोहरायै नमः। ॐ ताटङ्गयुगलीभश्रीदैकारिकनच्छदायै नमः। ॐ शुद्धविद्यां पुराकारद्विजपन्थिदयोज्ज्वलायै नमः। ॐ कर्पूरवेटिकामोदसमाकर्षिदिगन्तरायै नमः। ॐ निजसल्लापमाधुर्यविनिर्वसितगच्छप्त्यै नमः। ॐ मन्दस्मितप्रभापूरमज्जत्कामेशमानसायै नमः। ॐ अनाकलितसादृश्यचिबुकश्रीविराजितायै नमः। ॐ कामेशबद्धमाङ्गल्यसूत्रशोभितगन्धरायै नमः। ॐ कनकाङ्गदकेयूरकमनीयभुजामितायै नमः। ॐ रत्नग्रैवे चिन्ताकलोलमुक्ताफलामितायै नमः। ॐ कामेश्वरप्रेमरत्नमणिमतिपट्टस्तन्यै नमः। ॐ नाभ्यालवालिनमोहालिलताफलकुजद्वय्यै नमः। ॐ लक्षलोमलताधातासुन्नेयमध्यमायै नमः। ॐ स्तनभालन्मध्यपट्टबद्धवलित्रयायै नमः। ॐ अरुणारुणकौसुम्भवस्त्रवास्वत्कटितय्यै नमः। ॐ रत्नकिङ्किणिकारम्यदशनाधामभूषितायै नमः। ॐ कामेशव्यातसौभाग्यमार्गमोदयान्वितायै नमः। ॐ माणिक्यमुकुटाकारजानुद्वयविराजितायै नमः। ॐ इन्द्रगोपपरीक्ष्य
ॐ गूढगुल्फायै नमः ॐ पूर्वपृष्ठज्येष्ठप्रपदान्वितायै नमः ॐ नखादीदिसच्छन्ननमज्जनतमोगुणायै नमः ॐ पदद्वयप्रभाजालपराकृतसरोरुहायै नमः ॐ सिञ्जाणमणिमञ्जिरमण्डितश्रीपदाम्बुजायै नमः ॐ मलालिमन्दगमनायै नमः ॐ महालावण्यशेवदये नमः ॐ सर्वारुणायै नमः ॐ अनवद्याङ्ग्यै नमः ॐ सर्वाभरणभूषितायै नमः ॐ शिवकामेश्वरान्तस्थायै नमः ॐ शिवायै नमः ॐ स्वाधीनवल्लभायै नमः ॐ सुमेरुमन्दशृङ्गस्थायै नमः ॐ श्रीमन्नगरनायकायै नमः ॐ चिन्तामणिगृहान्तस्थायै नमः ॐ पञ्चब्रह्मासनस्थितायै नमः दम्बवनवासिन्यै नमः ॐ सुधासागरमध्यस्थायै नमः ॐ कामाक्ष्यै नमः ॐ कामदायिन्यै नमः ॐ देवर्षिगणसङ्गातस्तूयमानात्मवैभवायै नमः ॐ भण्डासुरवधोद्युक्तशक्तिसेनासमन्वितायै नमः ॐ सम्पत्करी समारूढसिन्धुरविजयसेवितायै नमः ॐ अश्वारूढादिजि अश्वकोटिकोटिविरावितायै नमः ॐ चक्रराजरथारूढसर्वायुधपरिष्कृतायै नमः ॐ गेयचक्ररथारूढमन्त्रिणीपरिसेवितायै नमः ॐ गिरिचक्ररथारूढदण्डदाता पुरस्कृतायै नमः ॐ ज्वालामालिन्याक्षिप्रवह्निप्राकारमध्यगायै नमः ॐ बण्डसैन्यवधोयुक्तशक्तिविक्रमहर्षितायै नमः ॐ नित्यापराक्रमाटोपनिरीक्षणसमुत्सुकायै नमः ॐ बण्डपुत्रवधोयुक्तबालाविक्रमनन्दितायै नमः ॐ मन्त्रिणी अम्बा विरचितविशङ्गवदतोषितायै नमः ॐ विशुक्लप्राणहरवालाय वीरनन्दितायै नमः ॐ कालसुरमुखालोककल्पितश्रीगणेश्वरायै नमः ॐ महागणेशनिर्विघ्नविघ्नयन्त्रप्रहर्षितायै नमः ॐ भण्डासुरेन्द्रनिर्मुक्तशस्त्रमध्यस्तवर्षिण्यै नमः ॐ कलाम्बुलिनकोत्पन्ननारायणशाकृत्यै नमः ॐ महापाशुपतास्ताग्निर्दग्धासुरसैनिकायै नमः ॐ कामेश्वरास्त्रनिर्दग्धसवण्डासुरशून्यकायै नमः ॐ ब्रह्मोपेन्द्रमहेन्द्रादिदेवसंसुतवैभवायै नमः ॐ हरनेत्राग्निसन्दग्धकामसञ्जीवनौषध्यै नमः ॐ श्रीमद्वाग्भवकूटैकस्वरूपमुखपङ्कजायै नमः ॐ कण्ठादकटिपद्यन्तमध्यकूटस्वरूपिण्यै नमः ॐ शक्तिकूटैकटापन्नकटयोद्भागधारिण्यै नमः ॐ मूलमन्त्रात्मिकायै नमः ॐ मूलकुटत्रयकलेवरायै नमः ॐ कुलामुदैकरसिकायै नमः ॐ कुलसङ्केतपालिन्यै नमः ॐ कुलाङ्गनायै नमः ॐ कुलान्तस्थायै नमः ॐ कौलिन्यै नमः ॐ कुलयोगिन्यै नमः ॐ अकुलायै नमः ॐ समयान्तस्थायै नमः ॐ समयाचार्यतत्परायै नमः ॐ मूलाधारैकनिलयायै नमः ॐ ब्रह्मग्रन्थिविवेदिन्यै नमः ॐ मणिपुरान्तोदितायै नमः ॐ विष्णुग्रन्थिविवेदिन्यै नमः ॐ आज्ञाचक्रान्तरावस्थायै नमः ॐ रुद्रग्रन्थिविवेदिन्यै नमः ॐ सहस्राम्बुजारूढायै नमः ॐ सुधासारविवर्षिण्यै नमः ॐ तणिलतासमरुच्यै नमः ॐ षट्चक्रोपरिसंस्थितायै नमः ॐ महाशक्त्यै नमः ॐ कुण्डलिन्यै नमः ॐ विसर्तन्तुतनीयस्यै नमः ॐ भवान्यै नमः ॐ भावनागम्यायै नमः ॐ भवारण्यायकायै नमः ॐ भद्रप्रियायै नमः ॐ भद्रमूर्तये नमः ॐ भक्तसौभाग्यदायिन्यै नमः ॐ भक्तिप्रियायै नमः ॐ भक्तिगम्यायै नमः ॐ भक्तिवश्यायै नमः ॐ भयापहायै नमः ॐ शम्भव्यै नमः ॐ शारदाराध्यायै नमः
ॐ शरण्ये नमः ॐ शर्वदायिन्ये नमः ॐ शांकर्ये नमः ॐ श्रीकर्ये नमः ॐ साध्वे नमः ॐ शरच्चन्द्रनिवारणायै नमः ॐ शातोदर्यै नमः ॐ शान्तिमत्यै नमः ॐ निराधारायै नमः ॐ निरञ्जनायै नमः ॐ निर्लेपायै नमः ॐ निर्मलायै नमः ॐ नित्यायै नमः ॐ निराकारायै नमः ॐ निराकुलायै नमः ॐ निर्गुणायै नमः ॐ निष्कलायै नमः ॐ शान्तायै नमः ॐ निष्कामायै नमः ॐ निरूपम्लवायै नमः ॐ नित्यमुक्तायै नमः ॐ निवेकायै नमः ॐ निष्प्रपञ्चायै नमः ॐ निराश्रयायै नमः ॐ नित्यशुद्धायै नमः ॐ नित्यबुद्धायै नमः ॐ निरावध्यायै नमः ॐ निरन्तरायै नमः ॐ निष्कारायै नमः ॐ निष्कलङ्कायै नमः ॐ निरुपादायै नमः ॐ निरेश्वरायै नमः ॐ निराधायै नमः ॐ रागवन्तन्यै नमः ॐ निर्मलायै नमः ॐ महादाशिन्यै नमः ॐ निश्चिन्तायै नमः ॐ निरहङ्कारायै नमः ॐ निर्मोहायै नमः ॐ मोहनाशिन्यै नमः ॐ निर्ममायै नमः ॐ ममतान्त्रे नमः ॐ निष्पापायै नमः ॐ पापनाशिन्यै नमः ॐ निष्क्रोधायै नमः ॐ क्रोधशमन्यै नमः ॐ निर्लोभायै नमः ॐ लोभनाशिन्यै नमः ॐ निसंशयायै नमः ॐ संशयन्यै नमः ॐ निर्भवायै नमः ॐ बाधाशिन्यै नमः ॐ निर्विकल्पायै नमः ॐ निराबाधायै नमः ॐ निर्वेदायै नमः ॐ वेदनाशिन्यै नमः ॐ निर्नाशायै नमः ॐ मृत्युमर्दनाय नमः ॐ निष्क्रियायै नमः ॐ निष्परिग्रहायै नमः ॐ निष्ठुरायै नमः ॐ निराचिकुरायै नमः ॐ निरापायायै नमः ॐ निरत्यायै नमः ॐ दुर्लभायै नमः ॐ दुर्गमायै नमः ॐ दुर्गायै नमः ॐ दुःखहन्त्रै नमः ॐ सुखप्रदायै नमः ॐ दुष्टदूरायै नमः ॐ दुराचारशमन्यै नमः ॐ दोषवर्जितायै नमः ॐ सर्वज्ञायै नमः ॐ सान्द्रकरुणायै नमः ॐ समाराधिकवर्जितायै नमः ॐ सर्वशक्तिमयै नमः ॐ सर्वमङ्गलायै नमः ॐ सर्वगतिप्रदायै नमः ॐ सर्वेश्वर्यै नमः ॐ सर्वमय्यै नमः ॐ सर्वमन्त्रस्वरूपिण्यै नमः ॐ सर्वयन्त्रात्मिकायै नमः ॐ सर्वतन्त्ररूपायै नमः ॐ मनोमय्यै नमः ॐ माहेश्वर्यै नमः ॐ महादेव्यै नमः ॐ महालक्ष्म्यै नमः ॐ गणप्रियायै नमः ॐ महारूपायै नमः ॐ महापूज्यायै नमः ॐ महापातकनाशिन्यै नमः ॐ महामायायै नमः ॐ महासत्त्वायै नमः ॐ महाशक्त्यै नमः ॐ महारत्यै नमः ॐ महाभोगाय ॐ महाबुद्ध्यै नमः ॐ महासिद्ध्यै नमः ॐ महायोगेश्वर्यै नमः ॐ महातन्त्रायै नमः ॐ महामन्त्रायै नमः ॐ महायन्त्रायै नमः ॐ महासनायै नमः ॐ महायागकमाराध्यायै नमः ॐ महावेदापूजितायै नमः ॐ महेश्वर महाकल्पमहाताण्डवसाक्षिण्यै नमः ॐ महाकामेश्वरमहेश्यै नमः ॐ महात्रिपुरसुन्दर्यै नमः ॐ चतुष्षष्टिविचाराढ्यायै नमः ॐ चतुष्षष्टिकलामय्यै नमः ॐ महाचतुष्षष्टिकोटियोगिनिगणसेवितायै नमः ॐ मनोविद्यायै नमः ॐ चन्द्रविद्यायै नमः ॐ चन्द्रमण्डलवर्णकायै नमः
ॐ चारुरूपायै नमः ॐ चारुहासायै नमः ॐ चारुचन्द्रकलाधरायै नमः ॐ चारुचरजगन्नाथायै नमः ॐ चक्रराजनिकेतनायै नमः ॐ पार्वत्यै नमः ॐ पद्मनारायणायै नमः ॐ पद्मनाभसमप्रभायै नमः ॐ पञ्चप्रेतासदाशिवायै नमः ॐ पञ्चब्रह्मस्वरूपिण्यै नमः ॐ चिन्मयै नमः ॐ परमानन्दायै नमः ॐ विज्ञानगणरूपिण्यै नमः ॐ ध्यानध्यानधेयरूपायै नमः ॐ धर्माधर्मविवर्जितायै नमः ॐ विश्वरूपायै नमः ॐ जागरण्यै नमः ॐ समन्त्यै नमः ॐ तेजसात्मिकायै नमः ॐ सुप्तायै नमः ॐ प्राज्ञात्मिकायै नमः ॐ तुर्यायै नमः ॐ सर्वावस्थाविवर्जितायै नमः ॐ सृष्टिकर्त्रे नमः ॐ ब्रह्मरूपायै नमः ॐ गोत्रे नमः ॐ गोविन्दरूपिण्यै नमः ॐ संहारिण्यै नमः ॐ रुद्ररूपायै नमः ॐ तिरोधानकायै नमः ॐ ईश्वर्यै नमः ॐ सदाशिवायै नमः ॐ अनुग्रहदायै नमः ॐ पञ्चकृत्यपरायणायै नमः ॐ भानुमण्डलरमणायै नमः ॐ भगवत्यै नमः ॐ पद्मनाभसहोदर्यै नमः ॐ उन्मेषनिमिषोत्पन्नपूर्णभोगरामायै नमः ॐ सहस्रशीर्षवदनायै नमः ॐ सहस्राक्षै नमः ॐ सहस्रवदे नमः ॐ ब्रह्मतीर्थजनन्यै नमः ॐ वर्णाश्रमविदायिन्यै नमः ॐ निजार्जारूपनिगमायै नमः ॐ पुण्यापुण्यफलप्रदायै नमः ॐ श्रुतिसीमन्तसिन्धुरिक्तपादाब्जधूलिकायै नमः ॐ सकलागमसन्दोषक्तिसम्पूर्णमौक्तिकायै नमः ॐ पुरुषार्थप्रदायै नमः ॐ पूर्णायै नमः ॐ भोगिन्यै नमः ॐ भुवनेश्वर्यै नमः ॐ अम्बिकायै नमः ॐ अनादिनिधनायै नमः ॐ हरिब्रह्मेन्द्रसेवितायै नमः ॐ नारायण्यै नमः ॐ नाररूपायै नमः ॐ नामरूपविवर्जितायै नमः ॐ ह्रीङ्कारै नमः ॐ ह्रीमते नमः ॐ रम्यै नमः ॐ रम्यायै नमः ॐ राजीवलोचनायै नमः ॐ रञ्जन्यै नमः ॐ रमण्यै नमः ॐ रस्यायै नमः ॐ रणकिङ्किणीमेखलायै नमः ॐ रमायै नमः ॐ राकेतुवदनायै नमः ॐ रतिरूपायै नमः ॐ रतिप्रियायै नमः ॐ रक्षाकर्यै नमः ॐ राक्षसज्ञै नमः ॐ रामायै नमः ॐ रमणलक्ष्मणायै नमः ॐ काम्यायै नमः ॐ कामकलारूपायै नमः ॐ कदम्बकुसुमप्रियायै नमः ॐ कल्याण्यै नमः ॐ जगदिकन्दायै नमः ॐ करुणारससागरायै नमः ॐ कलावत्यै नमः ॐ कलालापायै नमः ॐ कान्तायै नमः ॐ कादम्बरिप्रियायै नमः ॐ वरदायै नमः ॐ वामनायै नमः ॐ वारुणिमद्विक्वलायै नमः ॐ विश्वादितायै नमः ॐ वेदवेद्यायै नमः ॐ विन्ध्याचलनिवासिन्यै नमः ॐ विधात्रे नमः ॐ वेदजनन्यै नमः ॐ विष्णुमायायै नमः ॐ विलासिन्यै नमः ॐ क्षेत्रस्वरूपायै नमः ॐ क्षेत्रेश्यै नमः ॐ क्षेत्रक्षेत्रज्ञपालिन्यै नमः ॐ क्षयवृद्धिविनिर्मुक्तायै नमः ॐ क्षेत्रपालसमर्चितायै नमः ॐ विजयायै नमः ॐ विमलायै नमः ॐ वन्द्यायै नमः ॐ वन्दाविजयवत्सलायै नमः ॐ वामालिन्यै नमः ॐ वामकेश्यै नमः ॐ वाणिमण्डलवासिन्यै नमः ॐ भक्तिमालात्मकायै नमः ॐ पाशुपाशविमोचिन्यै नमः ॐ समृताशेषपाषण्डायै नमः
तापत्रयाग्निसन्तप्तसमालात्मचन्द्रिकायै नमः ॐ तारुण्यै नमः ॐ तापसारध्यायै नमः ॐ तनुमध्यायै नमः ॐ तमोपायै नमः ॐ चित्यै नमः ॐ तत्पदलक्षार्थायै नमः ॐ चिरेकलस्वरूपिण्यै नमः ॐ स्वात्मानन्दलविभूतब्रह्माद्यासत्तत्यै नमः ॐ परायै नमः ॐ प्रत्यक्षितरूपायै नमः ॐ पश्यन्त्यै नमः ॐ परदेवतायै नमः ॐ मध्यमायै नमः ॐ वैखरीरूपायै नमः ॐ वर्तमानसंसिकायै नमः ॐ कामेश्वरप्राणनाद्यै नमः ॐ कृतज्ञायै नमः ॐ कामपूजितायै नमः ॐ शृङ्गाररसपूर्णायै नमः ॐ जयायै नमः ॐ जालन्धरसिद्धायै नमः ॐ ज्ञानपीठनिलयायै नमः ॐ बिन्दुमण्डलवासिन्यै नमः ॐ नवोयागकुमाराध्यायै नमः ॐ हस्तर्पणतर्पितायै नमः ॐ सद्यप्रसादिन्यै नमः ॐ विश्वसाक्षिण्यै नमः ॐ साक्षिवर्जितायै नमः ॐ षडङ्गदेवतायुक्तायै नमः ॐ षाड्गुण्यपरिपूरितायै नमः ॐ नित्यक्लिन्नायै नमः ॐ निरूपामायै नमः ॐ निर्वाणसुतलायै नमः ॐ नित्यशोरश्रीकरूपायै नमः ॐ श्रीकण्ठारशैलिन्यै नमः ॐ प्रभावत्यै नमः ॐ प्रभारूपायै नमः ॐ प्रसिद्धायै नमः ॐ परमेश्वर्यै नमः ॐ मूलाकृत्यै नमः ॐ अव्यक्तायै नमः ॐ व्यक्ताव्यक्तस्वरूपिण्यै नमः ॐ व्यापिन्यै नमः ॐ विविधाकारायै नमः ॐ विद्याविद्यास्वरूपिण्यै नमः ॐ महाकामेश्वराय मुदालात्मकोपद्यै नमः ॐ वक्तारत्मोदेर्भानुमद्भानुसन्तत्यै नमः ॐ शिवादित्यै नमः ॐ शिवाराध्यायै नमः ॐ शिवामूर्त्यै नमः ॐ शिवङ्कर्यै नमः ॐ शिवप्रियायै नमः ॐ शिवपरायै नमः ॐ शिष्टेष्टायै नमः ॐ शिष्टपूजितायै नमः ॐ अप्रमेयायै नमः ॐ स्वप्रकाशायै नमः ॐ मनोवाचामगोचरायै नमः ॐ शिक्षक्त्यै नमः ॐ चेतनारूपायै नमः ॐ जडाशक्त्यै नमः ॐ गणात्मिकायै नमः ॐ गायत्र्यै नमः ॐ व्याहत्यै नमः ॐ सन्ध्यायै नमः ॐ द्विजवन्दानिषेवितायै नमः ॐ तत्त्वासनायै नमः ॐ तस्मै नमः ॐ तुभ्यं नमः ॐ मह्यै नमः ॐ पञ्चकोशान्तरस्थितायै नमः ॐ निसिंहमहिम्ने नमः ॐ नित्ययौवनायै नमः ॐ मदाशालिन्ये नमः ॐ मदाघूर्णितरक्ताक्षै नमः ॐ मदापाटलगन्धभूवे नमः ॐ चन्दननवनिग्धान्यै नमः ॐ चम्पेयकुसुमप्रियायै नमः ॐ कुशलायै नमः ॐ कोमलाकारायै नमः ॐ कुरुवल्लायै नमः ॐ कुलेश्वर्यै नमः ॐ कुलकुण्डालायै नमः ॐ कौरमागतपरसेवितायै नमः ॐ कुमारनाथाम्बायै नमः ॐ तुष्ट्यै नमः ॐ पुष्ट्यै नमः ॐ मत्यै नमः ॐ धृत्यै नमः ॐ शान्त्यै नमः ॐ स्वस्तिमत्यै नमः ॐ कान्त्यै नमः ॐ लोलाक्षकामरूपिण्यै नमः ॐ मालिन्यै नमः ॐ हंसिन्यै नमः ॐ मात्रे नमः ॐ मलयाचलवासिन्यै नमः ॐ सुमुख्यै नमः ॐ नारिण्यै नमः ॐ सुभ्रुवे नमः ॐ शोणायै नमः ॐ सुरनायकायै नमः ॐ कालकण्ठ्यै नमः ॐ कार्तिमत्यै नमः ॐ शोभिन्यै नमः ॐ सूक्ष्मरूपिण्यै नमः ॐ वज्रेश्वर्यै नमः ॐ वामदेव्यै नमः ॐ वयोवस्थाविवर्जितायै नमः ॐ सिद्धेश्वर्यै नमः ॐ सिद्धविद्यायै नमः
सिद्धामात्रे नमः ॐ यशस्विन्यै नमः ॐ विशुद्धिचक्रनिलयायै नमः ॐ आरक्तवर्णायै नमः ॐ त्रिलोचनायै नमः ॐ खड्गाङ्गरतिप्रहरणायै नमः ॐ वादनैकसमन्वितायै नमः ॐ पायसनप्रियायै नमः ॐ त्वष्टायै नमः ॐ पाशुलोकायङ्कर्यै नमः ॐ अमृतादिमहाशक्तिसंवृतायै नमः ॐ डाकिनीश्वर्यै नमः ॐ अनाथनिलयायै नमः ॐ श्यामायै नमः ॐ वदनद्वयायै नमः ॐ दर्शोज्ज्वलायै नमः ॐ अक्षमालादिधरायै नमः ॐ दुरिदसंस्थितायै नमः ॐ कालरात्र्यादिशक्त्योवृतायै नमः ॐ सिद्धौर्णप्रियायै नमः ॐ महावीरेन्द्रवरदायै नमः ॐ राकिणम्बासुरपिण्यै नमः ॐ मणिपुराजनिलयायै नमः ॐ वदनत्रयसंयुतायै नमः ॐ वज्रादिकायुधोपेतायै नमः ॐ कामव्याधिविरावतायै नमः ॐ रक्तवर्णायै नमः ॐ मांसनिष्ठायै नमः ॐ गुणान्नपीतमानसायै नमः ॐ समस्तभक्तसुखदायै नमः ॐ राकिण्यम्बासुरपिण्यै नमः ॐ स्वादिष्ठानम्बुजगतायै नमः ॐ चतुर्वक्त्रमनोहरायै नमः ॐ शुक्लाध्यायसम्पन्नायै नमः ॐ पीतवर्णायै नमः ॐ अतिगतवतायै नमः ॐ मेरोनिष्ठायै नमः ॐ मधुप्रीतायै नमः ॐ मन्दिर्यादिसमन्वितायै नमः ॐ दद्यान्नासक्तवीर्यायै नमः ॐ भागिनीरूपधारिण्यै नमः ॐ मूलाधारम्बुजारूढायै नमः ॐ पञ्चवक्त्रायै नमः ॐ अस्थिवस्थितायै नमः ॐ अंकुशादिप्रहरणायै नमः ॐ वरदादिनिषेवितायै नमः ॐ उद्धवदनासक्तचित्तायै नमः ॐ साकिन्यम्बासुरपिण्यै नमः ॐ आज्ञाचक्राजनिलयायै नमः ॐ शुक्लवर्णायै नमः ॐ षडाननायै नमः ॐ मज्जासंस्थायै नमः ॐ हंसवक्त्रिमुख्यशक्तिसमन्वितायै नमः ॐ हरिद्रानेत्ररसिकायै नमः ॐ हाकिनीरूपधारिण्यै नमः ॐ सहस्रदलपद्मस्थायै नमः ॐ सर्ववर्णोपशोभितायै नमः ॐ सर्वायुधरायै नमः ॐ शुक्लसंस्थितायै नमः ॐ सर्वतोमुख्यै नमः ॐ सर्वोदनप्रीतचित्तायै नमः ॐ याकिनम्बासुरपिण्यै नमः ॐ स्वाहायै नमः ॐ सदायै नमः ॐ अमर्त्यै नमः ॐ मेधायै नमः ॐ शुक्त्यै नमः ॐ स्मृत्यै नमः ॐ अनुत्तमायै नमः ॐ पुण्यकीर्त्यै नमः ॐ पुण्यलभ्यायै नमः ॐ पुण्यश्रवणकीर्तनायै नमः ॐ पुलोमरक्षितायै नमः ॐ बन्धमोचन्यै नमः ॐ बलदायकायै नमः ॐ विमर्शरूपिण्यै नमः ॐ विद्यायै नमः ॐ यदादिजगत्प्रसूवे नमः ॐ सर्वव्याधिप्रशमन्यै नमः ॐ सर्वमृत्युनिवारिण्यै नमः ॐ अग्रगण्यायै नमः ॐ अचिन्त्यरूपायै नमः ॐ कलिकल्मषदाशिन्यै नमः ॐ कात्यायन्यै नमः ॐ कालहन्त्रे नमः ॐ कमलाक्षनिषेवितायै नमः ॐ ताम्बूलपूरितमुख्यै नमः ॐ दाडिमीकुसुमप्रभायै नमः ॐ मृगाक्षै नमः ॐ मोहिन्यै नमः ॐ मुख्यायै नमः ॐ निरण्यै नमः ॐ नित्यरूपिण्यै नमः ॐ नित्यचित्तायै नमः ॐ भक्तनिधये नमः ॐ नियन्त्रे नमः ॐ निखिलेश्वर्यै नमः ॐ मैत्रादिवासलभ्यायै नमः ॐ महाप्रलयसाक्षिण्यै नमः ॐ परस्यै शक्त्यै नमः ॐ परायै निष्ठायै नमः ॐ प्रज्ञानगणरूपिण्यै नमः ॐ आदिपालनसायै नमः ॐ मत्तायै नमः ॐ मातृकावर्णरूपिण्यै नमः ॐ महाप्र
आत्मविद्यायै नमः ॐ महाविद्यायै नमः ॐ श्रीविद्यायै नमः ॐ कामसेवितायै नमः ॐ श्री षोडशाक्षरिविद्यायै नमः ॐ त्रिकुटायै नमः ॐ कामकोटिकायै नमः ॐ कटाक्षिङ्करभूतकमलाकोटिसेवितायै नमः ॐ शिरस्थितायै नमः ॐ चन्द्रविभायै नमः ॐ बालस्थायै नमः ॐ इन्द्रदानुभायै नमः ॐ हृदयस्थायै नमः ॐ रविप्रख्यायै नमः ॐ त्रिगुणान्तरदीपिकायै नमः ॐ दाक्षायण्यै नमः ॐ दैत्यहन्त्रे नमः ॐ दक्षयज्ञविनाशिन्यै नमः ॐ दलान्दोलितदीर्घाक्षै नमः ॐ जलहासोद्गरमुख्यै नमः ॐ गुरुमूर्तये नमः ॐ गुणानिधायै नमः ॐ गोमात्रै नमः ॐ गुहजन्मभूते नमः ॐ देवेशे नमः ॐ दानवीष्टायै नमः ॐ नालाकाशरूपिण्यै नमः ॐ प्रतिपन्मुख्यराकान्तनिधिमण्डलपूजितायै ॐ कलात्मिकायै नमः ॐ कलानाथायै नमः ॐ काव्यरापविमोदिन्यै नमः ॐ सुचारुगमावाणिसव्यदक्षिणसेवितायै नमः ॐ आदिशक्त्यै नमः ॐ अमेयायै नमः ॐ आत्मने नमः ॐ परमायै नमः ॐ पावनाकृतये नमः ॐ अनेककोटिब्रह्माण्डजनन्यै नमः ॐ दिव्यविग्रहायै नमः ॐ त्रिंकायै नमः ॐ केवलायै नमः ॐ तुल्यायै नमः ॐ कैवल्यवरदायिन्यै नमः ॐ त्रिपुरायै नमः ॐ श्रीजगद्वन्द्यायै नमः ॐ श्रीमूर्तये नमः ॐ त्रिविंशेश्वर्यै नमः ॐ त्र्यक्षर्यै नमः ॐ दिव्यगण्डाध्यायै नमः ॐ सिन्धूरतिलकाञ्चितायै नमः ॐ उमायै नमः ॐ शैलेन्द्रतनयायै नमः ॐ गौर्यै नमः ॐ गन्धर्वसेवितायै नमः ॐ विश्वगर्भायै नमः ॐ स्वर्णगर्भायै नमः ॐ अवरदायै नमः ॐ वागीश्वर्यै नमः ॐ ज्ञानगम्यायै नमः ॐ अपरिच्छेद्यायै नमः ॐ ज्ञानदायै नमः ॐ ज्ञानविग्रहायै नमः ॐ सर्ववेदान्तसंवेद्यायै नमः ॐ सत्यानन्दस्वरूपिण्यै नमः ॐ लोपामुद्राश्रितायै नमः ॐ लीलाक्लृप्तब्रह्माण्डमण्डलायै नमः ॐ अदृश्यायै नमः ॐ दृश्यरहितायै नमः ॐ विज्ञात्रायै नमः ॐ वेदवर्धितायै नमः ॐ योगिन्यै नमः ॐ योगादायै नमः ॐ योग्यायै नमः ॐ योगानन्दायै नमः ॐ युगन्तरायै नमः ॐ इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति स्वरूपिण्यै नमः ॐ सर्वाधारायै नमः ॐ सुप्रतिष्ठायै नमः ॐ सरसद्रूपधारिण्यै नमः ॐ अष्टमूर्तये नमः ॐ अजादित्रे नमः ॐ लोकयात्राविधायिन्यै नमः ॐ एकाकिन्यै नमः ॐ भूमरूपायै नमः ॐ निर्द्वैतायै नमः ॐ द्वैतवर्जितायै नमः ॐ अनन्तायै नमः ॐ वासुदायै नमः ॐ विद्यायै नमः ॐ ब्रह्मात्मैकस्वरूपिण्यै नमः ॐ बृहत्यै नमः ॐ ब्राह्मण्यै नमः ॐ ब्राह्म्यै नमः ॐ ब्रह्मानन्दायै नमः ॐ परिप्रियायै नमः ॐ भाषारूपायै नमः ॐ बृहत्सेनायै नमः ॐ भावाभावविवर्जितायै नमः ॐ सुकाराध्यायै नमः ॐ शुभाकर्यै नमः ॐ शोभनायै सुलभायै गत्यै नमः ॐ राजराजेश्वर्यै नमः ॐ राजशाहिन्यै नमः ॐ राजवल्लभायै नमः ॐ राजकृपायै नमः ॐ राजपीठनिवेशनिजाशितायै नमः ॐ राजलक्ष्म्यै नमः ॐ कौशलातायै नमः ॐ चतुरङ्गवलेश्वर्यै नमः ॐ साम्राज्यदारिण्यै नमः ॐ सत्यसन्ध्यायै
ॐ दीक्षितायै नमः ॐ दैत्यशमन्यै नमः ॐ सर्वलोकवशङ्कर्यै नमः ॐ सर्वार्थदात्रै नमः ॐ सावित्र्यै नमः ॐ सच्चिदानन्दरूपिण्यै नमः ॐ देशकालपरिच्छिन्नायै नमः ॐ सर्वदायै नमः ॐ सर्वमोहिन्यै नमः ॐ सरस्वत्यै नमः ॐ शास्त्रमयै नमः ॐ गुहाम्बायै नमः ॐ गुह्यरूपिण्यै नमः ॐ सर्वोपाधिविनिर्मुक्तायै नमः ॐ सदाशिवपतिवृत्तायै नमः ॐ सम्प्रदायेश्वर्यै नमः ॐ साधुने नमः ॐ यै नमः ॐ गुरुमण्डलरूपिण्यै नमः ॐ पुरोत्तीर्णायै नमः ॐ बलाढ्यायै नमः ॐ मायायै नमः ॐ मधुमत्यै नमः ॐ मय्यै नमः ॐ गणाम्बायै नमः ॐ वीरकाराध्यायै नमः ॐ कमलाङ्ग्यै नमः ॐ गुरुप्रियायै नमः ॐ स्वतन्त्रायै नमः ॐ सर्वतन्त्रेश्यै नमः ॐ दक्षिणामूर्तिरूपिण्यै नमः ॐ सनातनसमाराध्यायै नमः ॐ शिवाज्ञानप्रदायिन्यै नमः ॐ चित्कलायै नमः ॐ आनन्दकलिकायै नमः ॐ प्रेमरूपायै नमः ॐ प्रियङ्कर्यै नमः ॐ नामपारायणप्रियायै नमः ॐ नन्दिविद्यायै नमः ॐ नटेश्वर्यै नमः ॐ मिथ्याजनिष्ठानायै नमः ॐ मुक्तिदायै नमः ॐ मुक्तिरूपिण्यै नमः ॐ लास्यप्रियायै नमः ॐ लयकर्यै नमः ॐ लज्जायै नमः ॐ रम्भादिवन्दितायै नमः ॐ बाधावसुधावशुष्यै नमः ॐ पापारण्यवानरायै नमः ॐ दुर्भाग्यतुलवातुलायै नमः ॐ जलाध्वान्तविभवायै नमः ॐ भाग्याभिचन्द्रिकायै नमः ॐ भक्तचित्तकेकिगणागणायै योगपल्वतलम्भोलयै नमः ॐ मृत्युदारुद्रादिकायै नमः ॐ महेश्वर्यै नमः ॐ महाकाल्यै नमः ॐ महाग्रसायै नमः ॐ महाशनायै नमः ॐ अपर्णायै नमः ॐ चण्डिकायै नमः ॐ चण्डमुण्डासुरविशोदिन्यै नमः ॐ क्षराक्षरात्मिकायै नमः ॐ सर्वलोकेश्यै नमः ॐ विश्वधारिण्यै नमः ॐ विश्वदात्रे नमः ॐ सुभगायै नमः ॐ त्र्यम्बकायै नमः ॐ त्रिगुणात्मिकायै नमः ॐ स्वर्गापवर्गदायै नमः ॐ शुद्धायै नमः ॐ जपापुष्पनिभाकृतये नमः ॐ ओजोवत्यै नमः ॐ द्युतिधरायै नमः ॐ यज्ञरूपायै नमः ॐ प्रियाव्रतायै नमः ॐ दुरारभ्यायै नमः ॐ दुरादर्शायै नमः ॐ पाटलीकुसुमप्रियायै नमः ॐ महात्म्य ॐ विराटरूपायै नमः ॐ विरजसे नमः ॐ विश्वतोमुखे नमः ॐ प्रत्यङ्गरूपायै नमः ॐ पराकाशायै नमः ॐ प्राणदायै नमः ॐ प्राणरूपिण्यै नमः ॐ मार्ताण्डवैरवाराध्यायै नमः ॐ मन्त्रिनिजस्त्यराजधुरे नमः ॐ त्रिपुरेश्यै नमः ॐ जयत्सेनायै नमः ॐ निःश्रेयुण्यायै नमः ॐ परापरायै नमः ॐ सत्यज्ञानानन्दरूपायै नमः ॐ सामरस्यपरायणायै नमः ॐ कपालिन्यै नमः ॐ कलामल्लायै नमः ॐ कामदूहे नमः ॐ कामरूपिण्यै नमः ॐ कलाहीरायै नमः ॐ काव्यकलायै नमः ॐ रसज्ञायै नमः ॐ रसशैलायै नमः ॐ पुष्टायै नमः ॐ पुरातनायै नमः ॐ पूज्यायै नमः ॐ पुष्करायै नमः ॐ पुष्करेक्षणायै नमः ॐ परस्मै ज्योतिषे नमः ॐ परस्मै धाम्ने नमः ॐ परमाणवे नमः ॐ परात्परायै नमः ॐ पाशहस्तायै नमः ॐ पाशहन्त्रे नमः ॐ परमन्त्रवेदिन्यै नमः ॐ
सत्यावृतायै नमः ॐ सत्यरूपायै नमः ॐ सर्वान्तर्यामिन्यै नमः ॐ सत्यै नमः ॐ ब्रह्मण्यै नमः ॐ ब्रह्मणे नमः ॐ जनन्यै नमः ॐ बहुरूपायै नमः ॐ उदार्शितायै नमः ॐ प्रसर्वित्रे नमः ॐ प्रचण्डायै नमः ॐ आज्ञायै नमः ॐ प्रतिष्ठायै नमः ॐ प्रकटाकृतायै नमः ॐ प्राणेश्वर्यै नमः ॐ प्राणदात्रे नमः ॐ पञ्चाशक्तिरूपिण्यै नमः ॐ विशुङ्खलायै नमः ॐ विविक्तस्रायै नमः ॐ वीराभद्रे नमः ॐ व्याघ्रसूरे नमः ॐ मुकुन्दायै नमः ॐ मुक्तिलीलायै नमः ॐ पूर्णविद्यारूपिण्यै नमः ॐ भावन्यायै नमः ॐ भवलोकन्यै नमः ॐ भवचक्रवर्तिन्यै नमः ॐ छन्दसारायै नमः ॐ शास्त्रसारायै नमः ॐ मन्त्रसारायै नमः ॐ दालोदर्यै नमः ॐ उदारकीर्तायै नमः ॐ उदामवैभवायै नमः ॐ वर्णरूपिण्यै नमः ॐ जन्ममृत्युजरातप्तजनश्रान्तिदायिन्यै नमः ॐ सर्वोपनिषदुष्टायै नमः ॐ शान्तचित्तकार्तिकायै नमः ॐ गम्भीरायै नमः ॐ गगनान्तस्थायै नमः ॐ गर्णितायै नमः ॐ गानलोलुपायै नमः ॐ कल्पनारहितायै नमः ॐ काष्ठायै नमः ॐ कान्तायै नमः ॐ कान्तारविग्रहायै नमः ॐ कार्यकारणविमुक्तायै नमः ॐ कामचैरित्रवन्दितायै नमः ॐ कलाकानाथकान्तायै नमः ॐ लीलाविग्रहधारिण्यै नमः ॐ अजायै नमः ॐ शरणविमुक्तायै नमः ॐ बुद्धायै नमः ॐ शिल्पप्रसारिण्यै नमः ॐ अन्तर्मुखसमारभ्यायै नमः ॐ बहिर्मुखसुदुर्लभायै नमः ॐ क्षयै नमः ॐ त्रिवर्गनीलायै नमः ॐ त्रिष्ठायै नमः ॐ त्रिपुरपालिन्यै नमः ॐ निरामायै नमः ॐ निरालम्बायै नमः ॐ स्वापरामायै नमः ॐ सदाशित्यै नमः ॐ संसारभागनिर्वाणसंधानपण्डितायै नमः ॐ यज्ञप्रियायै नमः ॐ याज्ञकर्त्रे नमः ॐ यजमानस्वरूपिण्यै नमः ॐ धर्मदातायै नमः ॐ धनदक्षायै नमः ॐ धनधान्यविवर्धिन्यै नमः ॐ विप्रप्रियायै नमः ॐ विप्ररूपायै नमः ॐ विश्वब्रह्माण्डकारिण्यै नमः ॐ विश्वप्रसायै नमः ॐ विद्रुमायै नमः ॐ वैष्णव्यै नमः ॐ विष्णुरूपिण्यै नमः ॐ आयुन्यै नमः ॐ योनिनीलायै नमः ॐ कुकाष्ठायै नमः ॐ कुलारूपिण्यै नमः ॐ विरामूर्तिप्रियायै नमः ॐ वीरायै नमः ॐ निष्कम्यायै नमः ॐ नाररूपिण्यै नमः ॐ विज्ञानकरुणायै नमः ॐ कलयायै नमः ॐ विद्वद्गायै नमः ॐ वेदवासनायै नमः ॐ तत्त्वादिकायै नमः ॐ तत्त्वमायै नमः ॐ तत्त्वमार्तस्वरूपिण्यै नमः ॐ सामगानप्रियायै नमः ॐ सौम्यायै नमः ॐ सदाशिवकुटुम्बिन्यै नमः ॐ सर्वव्यापसर्वमार्गस्थायै नमः ॐ सर्वकार्यनिर्वाहिन्यै नमः ॐ स्वस्थायै नमः ॐ स्वभावमधुरायै नमः ॐ धीरायै नमः ॐ गिरासमर्चितायै नमः ॐ चैतन्यसमाराध्यायै नमः ॐ चैतन्यकुसुमप्रियायै नमः ॐ सरोदितायै नमः ॐ सदाकृष्णायै नमः ॐ तारुणादिपातकायै नमः ॐ दक्षिणारध्यायै नमः ॐ तरस्मै रामकामजायै नमः ॐ श्रीमात्यै नमः ॐ श्रुतिसंस्कृतवेदवायै नमः ॐ रास्मिन्यै नमः ॐ मानवत्यै नमः
पंचमेताचारशायिन्यै नमः ॐ पंचम्यै नमः ॐ पंचभूतेश्यै नमः ॐ पंचशक्तिचारिण्यै नमः ॐ शाश्वत्यै नमः ॐ शाश्वतेश्वर्यायै नमः ॐ शान्तायै नमः ॐ शाम्भोयिन्यै नमः ॐ दारायै नमः ॐ दारसुतायै नमः ॐ धन्यायै नमः ॐ धर्मिण्यै नमः ॐ धर्मवर्णिन्यै नमः ॐ लोकातीतायै नमः ॐ सर्वातीतायै नमः ॐ क्षमाविकायै नमः ॐ बन्धुकाकृष्णप्रत्यायै नमः ॐ बालायै नमः ॐ वीरानोरिण्यै नमः ॐ सुमङ्गल्यै नमः ॐ सुधाकर्यै नमः ॐ सुरेश्वर्यायै नमः ॐ सुवासिन्यै नमः ॐ सुवासनार्चनप्रायै नमः ॐ अशोभनायै नमः ॐ श्रामानसायै नमः ॐ बिन्दुतर्पणसन्तुष्टायै नमः ॐ पूर्वजायै नमः ॐ त्रिपुराम्बिकायै नमः ॐ दासमुद्रासमाराध्यायै नमः ॐ त्रिपुरश्रीशङ्कर्यै नमः ॐ ज्ञानमुद्रायै नमः ॐ ज्ञानगम्यायै नमः ॐ ज्ञानगेयस्वरूपिण्यै नमः ॐ योनिमुद्रायै नमः ॐ श्रीकान्तेश्यै नमः ॐ श्रीगुरायै नमः ॐ अम्बायै नमः ॐ श्रीगोरागायै नमः ॐ अनागायै नमः ॐ अद्भुतचारित्रायै नमः ॐ वर्षितार्थप्रदायिन्यै नमः ॐ आभ्यासतीशं ॐ शराद्वादीतरूपिण्यै नमः ॐ आव्याजकारामूर्तये नमः ॐ अज्ञानद्वादीपिकायै नमः ॐ बालगोपदीपिकायै नमः ॐ सर्वानन्दशासनायै नमः ॐ चक्रराजलीलायै नमः ॐ श्रीमत्पुरसुन्दर्यै नमः ॐ श्रीशिवायै नमः ॐ शिवशक्तिरूपिण्यै नमः ॐ ललिताम्बिकायै नमः ऐं हृदयाय नमः क्लीं शिरसे स्वाहा सौः शिखायै वषट् ऐं कवचाय हुं क्लीं नेत्रत्रयाय वौषट् सौः अस्त्राय फट् भूर्भुवस्वरोमिदिग्विमोकः ध्यानं सिन्धूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत् तारानायकशेखरां स्मितमुखीं आपीनवक्षोरुहां पाणिभ्यामलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् पराम् अम्बिकाम् अरुणां करुणातरङ्गिताक्षिं धृतपाशाङ्कुशपुष्पबाणचापां अणिमादिविधावतां मयूखैरमितियेव विभावये भवानीं ध्यायेत् पद्मासनस्तां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसत् हेमपद्माम्बराङ्गीं सर्वालङ्कारयुक्तां सततमवेदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुदनुतां सर्वसम्पदप्रदात्रीं सकुङ्कुमविलेपणामलिकचुम्बिकस्तुरिकां समन्दहसितेक्षणां सशरचापपाशाङ्कुशाम् अशेषजनमोहिनीं मरुणमाल्यभूषाम्बरां जपाकुसुमभासुरां जपविधौ स्मरेदम्बिकां लम्पृतितत्त्वात्मिकायै श्रीललिताम्बिकायै गन्धं परिकल्पयामि अमाकाशतत्त्वात्मिकायै श्रीललिताम्बिकायै पुष्पाणि यं वायुतत्त्वात्मिकायै श्रीललिताम्बिकायै धूपम् आग्रापयामि रम्वणितत्त्वात्मिकायै श्रीललिताम्बिकायै दीपं दर्शयामि वममृतत्वात्मिकायै श्रीललिताम्बिकायै अमृतं महानैवेद्यं निवेदयामि संसर्गतत्त्वात्मिकायै श्रीललिताम्बिकायै सर्वोपचार पूजां समर्पयामि गुह्यातिगुह्यगोप्तृत्वं गृह्णात् अस्मत्कृतं जपं
सिद्धिर्भवतु मे देवी त्वत्प्रसादान् मयि स्थिरा यदक्षरं पदं भ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देवी नारायणि नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वरी। You've been hearing Prabhalji sing Shukla Yajurveda, now you will hear Krishna Yajurveda. Durga Suktam, Shri Suktam, Meda Suktam. Om Jata Vedase Sunuva Maso Mamarati Yato Nidaha Divedaha Sanah Parishadati Durga Nivishwa Nave Vasindhunduritat Yagnihi तामग्निवर्णां तपसाज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुदरसिदरसे नमः अग्ने त्वं वारयानभ्यो अस्मान् स्वस्तिभिरजु दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवातोकाय तनयाय संयोः विश्वानि नो दुर्गः जातवेदः सिन्धुन्ननावा दुरितादिपर्षि अग्ने अत्रिपन्मनसा गृणानोऽस्माकं बोध्यविता तनूनां पृतनाचिदगं सकमानमुग्रमग्निगं हुवेम परमा चदस्ताते सनः परिषदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषि कमेढ्यो अध्वरेषु सनाश्च होता नव्यच्च सत्सि स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यञ्च सौभगमायजस्वा गोभिर्जुष्टमयुजोनषिक्तन्तवेन्द्रविष्णारुणसञ्चरेमा नाकस्य पृष्ठमपि संवसानो वैष्णवीं लोक इहमादयन्ताम् कात्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गः प्रचोदयात् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वां रथमद्यां स्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां कांशोस्मितां हिरण्यप्राकारामार्द्राञ्ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिगो बह्वये श्रियं चन्द्रां प्रभासां यशसाज्वलन्तीं श्रियल्लोके देवजुष्टामुतारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तपवृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैतु मां देवतः कीर्तिश्च मणिना सह प्रातद्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृज्यं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमर्धञ्च सर्वान् निर्नुत मे गृहात् गन्धद्वारान्द्वरादर्शां नित्यपुष्टां करेषिणीं ईश्वरेगं सर्वभूतानां त्वामिगो बह्वये श्रियं मनसः काममाकूतिं वाचः सत्यमजीमहे
పశూనాం రూపమన్నస్య మయశ్రేష్ట్రయతాం యసః కర్దమేణ ప్రజాభూతామగితం భవ కర్దమా శ్రియం వాసగమే గులే మాతరం పద్మమాలినీం ఆపశ్రితంతు స్నిగ్ధాని చిక్లీతమసమే గృహే నిజ దేవీం మాతరగ్గశ్రియం వా సయమే గులే ఆర్ద్రాం పుష్కరణీం పుష్టిం సువర్ణాం హేమమాలినీం సూర్యాం హిరణ్మయీం లక్ష్మీం జాతవేదో మఆవహ ఆర్ద్రాం యష్కరణీం యష్టిం పింగళాం పద్మమాలినీం చంద్రాం హిరణ్మయీం లక్ష్మీం జాతవేదో మఆవహ తాం మఆవహ జాతవేదో లక్ష్మీమనపగామినీం యస్యాం హిరణ్యం ప్రభూతం గావో దాస్యోస్మానే విందేయం పురుషానహం మహాదేవ్యై చ విద్మహే విష్ణుపత్నే చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ ఓం మేధా దేవీ జుషమానాన ఆగాత్ విశ్వాచీ భద్రా సుమనస్యమానా త్వయా జుష్టానుతమానా దురుక్తాన్ బృహద్వదేమ విదథే సువీరాః త్వయా జుష్టర్షిద్భవజ దేవి త్వయా బ్రహ్మా గదశ్రీరుతత్వయా త్వయా జుష్టశ్చిత్రం విందతే వసుధానో జుషస్వ ద్రవిణో న మేధే మేధాం మ ఇంద్రో దధాతు మేధాం దేవీ సరస్వతీ మేధాం మే అశ్వినా ఉభావా దత్తాం పుష్కరస్రజా అప్సరాసు జయా మేధా గంధర్వేషు జగన్మనః దైవీ మేధా సరస్వతీ సామాం మేధాసురభిర్జుషతాగ్స్వాహా ఆమాం మేధాసురభిర్విశ్వరూపా హిరణ్యవర్ణా జగతి జగమ్యా ఊర్జస్వతి పయసా పిన్వమానా సామాం మేధా సుప్రతిగాజుషంతాం మయి మేధాం మయి ప్రజాం మయి యజ్ఞస్తేజో దధాతు మయి మేధాం మయి ప్రజాం మయి ఇంద్రియం దధాతు మయి మేధాం మయి ప్రజాం మయి సూర్యో భ్రాజో దధాతు వాగ్దేవ్యై చ విద్మహే బ్రహ్మపత్నే చ ధీమహి తన్నో వాణీ ప్రచోదయాత్ హంస హంసాయ విద్మహే పరమహంసాయ ధీమహి తన్నో హంస ప్రచోదయాత్ దుర్గాలక్ష్మీ సరస్వత్యై నమో నమః. हम चांद करेंगे, पंडित जी करेंगे या हम मंत्र पढ़ते हैं. ఓం ధూరచిదోర్వధోర్వంతం ధూర్వతంయోస్మాన్ ధూర్వచితం ధూర్వయం వయం ధూర్వామస్తం దేవానామసి సస్నితమం పప్రతమం జుష్టతమం మన్యేతమం దేవహూతమకృతమధివిర్ధానం నిర్గంహస్వమాక్వార్మిత్రశ్చత్వా చక్షుషా ప్రేక్షే మాభేర్మా సంవిత్థా మాత్వాహ్యయం శిషం దశాంగం కుగ్గులం ధూపం సుగంధం సుమనోహరం ఆగ్రేయ సర్వదేవానాం ధూపోయం ప్రతిగర్హతాం దుర్గాలక్ష్మీ సరస్వత్యై నమో నమః. మంటపసిదావాజతమద్దేవతాభ్యో నమో నమః. ధూపమాగ్రాపయామి. ధూపమాగ్రాపయామి. ధూపానంతరం ఆచమనీయం సమర్పయామి. ఓం దీభ్యస్వజాతవేదో భగ్నన్నరితిం మమ పశోగశ్చ మహ్యమావహ జీవనం చ దిశోదితా మానోహికం సేజ్జాతవేదో గామశ్వం మృఢం జగత్ అభిప్రదగ్న ఆగహే శ్రియా మా పరిబాధయ. దుర్గాలక్ష్మీ సరస్వత్యై నమో నమః. మంటపతిదావాజతమద్దేవతాభ్యో నమో నమః. సాక్షాత్ ప్రత్యక్ష దీపం సందర్శయామి. దీపానంతరం ఆచమనీయం సమర్పయామి. ఆచమనీయం సమర్పయామి. నైవేద్యం
ஓம் போர்புவஸ்வஹ ஓம் ரிதந்த்வா சத்யேன பரிஷிஞ்சாமீதி சாம்பரிஷிஞ்சதே போர்புவஸ்வஹ தத்சவிதுர்வரேண்யம் भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् देवसवितः प्रसुवा ऋतन्त्वा सत्येन परिषिञ्चामि अमृतमस्तु अमृतोपस्तरणमसि ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा दुर्गालक्ष्मी सरस्वती नमो नमः आवाहित समस्त देवताभ्यः नमो नमः गुडमिश्रित भक्ष्यविशेषम् एतत् सर्वं यथाभागं निवेदयामि आचमनीयं समर्पयामि अमृतापिधानमसि भोर्भुवस्सुवः पूगीफलसमायुक्तं नागवल्लीदलैरुतं कर्पूरचूर्णतं युक्तं ताम्बूलं प्रतिगृह्यतां कर्पूरताम्बूलादि समस्तोपचारपूजां समर्पयामि ॐ आत्मन्नात्मन्नित्यामन्त्रयता तस्मै दशमगं होद प्रत्यशृणोत् स दशहूतो भवत् दशहूतो हवैनामैषः तं वा एतं दशहूतगं सन्तं दशहूतेत्याचक्षते परोक्षेण परोक्षप्रियाय विहिदेवाः आत्मन्नात्मन्नित्यामन्त्रयता तस्मै सप्तमगं होद प्रत्यशृणोत् स सप्तहूतो भवत् सप्तहूतो हवैनामैषः तं वा एतगं सप्तहूतगं सन्तं सप्तहूतेत्याचक्षते परोक्षेण परोक्षप्रियाय विहिदेवाः आत्मन्नात्मन्नित्यामन्त्रयता तस्मै षष्ठमगं होद प्रत्यशृणोत् षड्ढूतो भवत् षड्ढूतो हवैनामैषः तं वा एतगं षड्ढूतगं सन्तं षड्ढूतेत्याचक्षते परोक्षेण परोक्षप्रियाय विहिदेवाः ॐ साङ्गृह्ण्येष्ट्यायजते इमां जनतागं सङ्गृह्णानीति द्वादशारत्ने रसना भवति द्वादशमासात् संवत्सरः संवत्सरमेवावरुन्धे मौञ्जी भवति ऊर्ध्वै मुञ्जाः ऊर्जमेवावरुन्धे चित्रानक्षत्रं भवति चित्रं वा एतत्कर्म यदस्वमेधः समृद्ध्यै दुर्गालक्ष्मी सरस्वती नमो नमः मण्टपसिदावायतमुद्देवताभ्यो नमो नमः सर्पोपचारार्थे सर्वमङ्गलप्राप्त्यर्थम् अलङ्कारदीपं सन्दर्शयामि इन्द्रस्तोमेन पञ्चदशेन मध्यमिदं वातेन सगरेण रक्षां धारयामि ॐ राजाधिराजाय प्रसख्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः नीराञ्जनं सुमाङ्गल्यं कोटिसूर्यसमप्रभा अहं भक्त्या प्रदास्यामि श्रीकुरुष्वदयानिधे दुर्गालक्ष्मी सरस्वती नमो नमः मण्टपसिदावाचनमुद्देवताभ्यो नमो नमः सर्वोपचारार्थे सर्वमङ्गलप्राप्त्यर्थम् उत्तरनीराञ्जनं सन्दर्शयामीन्द्रस्तोमेन पञ्चदशेन मध्यमिदं वातेन सगरेण रक्षां धारयामि ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पुष्पवान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पुष्पवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम्
आयतनवान् भवति यो अग्नेरायतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमथ आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमथ आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योऽप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठति राजाधिराजाय प्रसज्य साहिने नमो वयं वै ईश्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै ईश्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुदरसे नमः महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् वाग्देव्यै च विद्महे ब्रह्मपत्नी च धीमहि तन्नो वाणी प्रचोदयात् यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः मण्टपस्यावायुतमुद्देवताभ्यो नमो नमः वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि सुवर्णपुष्पं समर्पयामि समस्तोपचारपूजां समर्पयामि ॐ यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे प्रकृष्टपापनाशाय प्रकृष्टफलसिद्धये प्रदक्षिणं करोमि त्वां प्रसीद परमेश्वरी अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वरी आवाहितमुद्देवताभ्यो नमो नमः अनन्तकोटिप्रार्थना प्रदक्षिण नमस्कारान् समर्पयामि ॐ देवदेवोत्तम देवता सार्वभौम श्रीमदखिलाण्डकोटिब्रह्माण्डनायक चतुर्वेदप्रिया चतुर्वेदमवधारय ॐ अग्निमीले पुरोहितं यज्ञस्य देवमृत्युजं होतारं रत्नधातमं हरिः ॐ इषेत्वोर्जेत्वा वायवस्तोपायवस्तदेवोपस्सविता प्रार्पयतु श्रेष्ठतमाय कर्मणे ॐ गणानां त्वा गणपतिं त्वा गणपतिं गणपतिं हवामहे गणपतिं त्वा हवामहे गणपतिं हवामहे गणपतिं हवामहे कविं हवामहे गणपतिं हवामहे कविं गणपतिमिति गणपतिं हवामहे कविं हवामहे कविं कवीनां कविं हवामहे कविं
కవిం కవీనాం కవీనాం కవిం కవిం కవీనాముపమశ్రవస్తమముపమశ్రవస్తమం కవీనాం కవిం కవిం కవీనాముపమశ్రవస్తమం కవీనాముపమశ్రవస్తమముపమశ్రవస్తం కవీనాం కవీనాముపమశ్రవస్తమం ఉపమశ్రవస్తమమిత్యుపమశ్రవః తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణాం జ్యేష్ఠరాజం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణో బ్రహ్మణో బ్రహ్మణాం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణః జ్యేష్ఠరాజమితి జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణో బ్రహ్మణో బ్రహ్మణాం బ్రహ్మణాం బ్రహ్మణస్పతే పతే బ్రహ్మణో బ్రహ్మణాం బ్రహ్మణాం బ్రహ్మణస్పతే బ్రహ్మణస్పతే పతే బ్రహ్మణో బ్రహ్మణస్పత ఆపతే బ్రహ్మణో బ్రహ్మణస్పత ఆ పత ఆపతే పత ఆనో న ఆపతే పత ఆనః ఆనో న ఆన శృణ్వన్ శృణ్వన్న ఆన శృణ్వన్ న శృణ్వన్ శృణ్వన్నో న శృణ్వన్నోతిభిరూతిభిः శృణ్వన్నో న శృణ్వన్నోతిభిः శృణ్వన్నోతిభిరూతిభిः శృణ్వన్ శృణ్వన్నోతిభిः సీదసీదోతిభిः శృణ్వన్ శృణ్వన్నోతిభిः సీద ఊతిభిः సీదసీదోతిభిరూతిభిः సీదసాదనగం సాదనగం సీతోతిభిः ఊతిభిः సీదసాదనం ఊతిభిరిత్యూతిభిः సీదసాదనగం సాదనగం సీదసీదసాదనం సాదనమితి సాదనం ఓం అగ్న ఆయాహివీతయే గృహాణో హవ్యదాతయే నిహోతా సత్సిబర్గిషి ఓం ఆభిత్వా శూరణో నుమో వా ఆధుగ్ధా ఇవ ధేనవ ఈశానమస్య జగతః శుభాం దృశాం ఆయిషానామ ఇంద్రాః తాస్తూషా హోవాః హావువా అసి ఓం షన్నో దేవీరభిష్టయ ఆపో భవంతు పీతయే శంయోరభిస్రవంతు నః హరిః ఓం అథాతో దర్శపూర్ణమాసో వ్యాఖ్యాస్యామః సాయమగ్నిహోత్రం హుత్వా అన్యమాహవనీయం ప్రణీయ అగ్నిరన్వాదధాతి న్యగదస్యోన్యమగ్నిం ప్రణయతి ఆజ్యం పురుషబీదానం పురుహూతం పురస్కృతం పరమేకాక్షరం బ్రహ్మ్యాం వ్యక్తావ్యక్తం సనాతనం స్వస్తి ప్రజాభ్య పరిపాలయంతాం న్యాయ్యేన మార్గేణ మహిం మహిషాః గోబ్రాహ్మణేభ్యः శుభమస్తు నిత్యం లోకాः సమస్తాः సుఖినో భవంతు కాలే వృద్ధపర్జన్య ప్రతివేదితాలనే దేశోయం క్షోభరిగితో భూసరాः సంతు నిర్భిజాः అపుత్రాः పుత్రిణः సంతు పుత్రిణः సంతు పౌత్రిణः అధనాः స్వధనాः సంతు జీవంతు శరదాం శతం ఓం So for all of you, Kailasnathji has been at this for 40 plus years. And this is just a little sample of what he does, which is basically the ending of his pujas. They start very young. Still today in India, in the state he comes from, in Tamil Nadu, we have a common friend named Sitaraman, where we all lived at one time together for some time. He runs a Ved Pathshala, and I don't know how many students he has now. I haven't spoken to him recently. Last I spoke to him, he had about 75 students living with him at his house, studying there, and I think they study from 4 to 8 years, depending on how much the individual wants to study. What you heard at the end now are all 4 Vedas. Rigveda, then because he's Yajurveda and he's a Ghanapati from Yajurveda. Ghanapati means, it, for those of you who know the mantra we sing on Monday mornings, Om Gananam Tvam Jyeshtadajam. So that mantra is broken up mathematically, and not just that mantra, but many other mantras also. And that takes another, I think, 4 years. Ghanapati ke liye kitna? 2 saal cha? Another 4 years after you studied the Vedas. So you study the Vedas,
and then you stay with the Guru another 4 years just to study one Ghana part. And then if you want to study more Ghana parts of more Vedas, then you have to find another Guru who will teach you more mantras. So depending on, for those who are in the medical field, depending on how much you want to specialize, you keep specializing. And then after that, you heard Samaveda, which is a little bit more musical, and which is where all our music comes from, followed by the Atharva Veda. And then technically, in traditional South Indian puja, we also have music and dance. So if you go to temples, especially in Tamil Nadu, you will find that there is, of course, the priest who does his puja. Then normally, like his niece, who was our priest at one time, Ramchandra Bhatt, his daughter became a dancer, correct? And then she also became a doctor in Michigan. So now she's in Albany practicing. But back then, she's a plastic surgeon now. His son is a doctor whom we visited when he was born in Queens, New York, I think in 89. Then he had 92. Okay. And then he has a daughter, Kripa, I think, right? Second one, Kripa. She is a teacher. She's also medical. The second one. Choti nahi, badi wali. Huh? Okay. और छोटा वाला 8th grade. बस बड़ा नहीं हुआ अभी. So his second daughter, I thought, was learning or working to become a teacher. That's what our last conversation was. But now he's saying she's in the second year at Chapel Hill, becoming a doctor also. The third one, which I thought was in high school, but he says she's only in 8th grade now. So there's 3 of them, himself, his brother-in-law, Ramchandra Bhatt, who is a farmer in Florida. Devyani has visited him down there. A very American Indian name. And he was also in Michigan, but then he decided that he wanted to kind of take it easy. Kailashnath doesn't take it easy yet. On the days like this, when it's an auspicious day, he gets up really early in the morning, drives sometimes 3 hours, I think, or whatever, goes, does one puja, then drives again, goes another puja, and then gets home late at night. Because in Indian tradition, we follow the moon calendar. And so everything is done by the moon. So today is the 7th day of the moon. Tomorrow is the 8th and 9th day of the moon. So tomorrow he will be extremely busy, I guess, going many places. So he decided to come visit us today. In the modern society, we actually don't follow the moon calendar. But if we begin to understand a little bit of the moon and begin to live by the moon, life will become a little bit better. But we see the sun. If you look at the moon today, it's exactly half because it's the 7th day. Because on the 15th day will be the full moon, which will be on Tuesday and Wednesday. Tuesday night we'll celebrate Baba Muktananda's lunar Mahasamadhi. Many people don't understand this. What is solar? What is lunar? Solar is the same day every year, which is the 2nd of October. Lunar, it changes according to the full moon. So this year it is on the 19th and the 20th. Because people who try to look at when is the full moon is when it's fullest, which is at night. And Baba Muktananda took Samadhi on the fullest night, fullest moon night, on the 2nd of October in 1982. So all his pujas that he does are based upon the moon. So people have pujas done based on the issues they have at home, based on the planet that is a little bit, in the way. But then you need such priests. And as I tried to share this past Sunday, the priest himself has to be committed and dedicated. I was telling Prabal when he came up the other day and was like looking a little bit exasperated, I think is what the word I would use. Just like, oh my God. I said, now Prabal, imagine, Lavarji gets up at 4 a.m., first does his own puja, first takes a bath, then does his own puja because bath is important, then does his own puja, and then after his own puja, which also includes jap of the Gayatri. I don't know how much Gayatri he does. One mala is half an hour, I think. And then
an offering to his ancestors, tarpan, and then some chanting just to relax. So whoever is Lavarji's neighbor doesn't like him because he wakes up so early in the morning. And so from 4:30 a.m. till about 8 a.m., that's how many hours? 3.5 hours in the morning. He does that, and in the evening again, half an hour. So he's telling Prabhupada, he does that in the morning, then he would come here and would do puja here, then he'd do the Chandipat, then he'd do the individual pujas, then take a shower in the evening, come and do the puja here. While we did the Lalita, he would do his Sandhya, Arati, and then if he was fasting, one meal, which was lunch. And so that's how committed you find these people. So for those people who think I have been doing the same thing for 10 years, these people have no choice but to do it for a lifetime. And maybe not just one lifetime, but possibly, Pandit kitne lifetime ho gaya? Because it's only when I think you've been doing it for lifetimes that you're born again into such a family where you can just take up doing that again at 8 years of age. At 8 years of age, you have the third ceremony, your parents leave you with your guru, and that's it. Your life begins there at that age. So we're grateful to such people even today who are continuing this tradition, because it's not easy. In his ancestor days, the landlords, the kings supported them economically. So they didn't have to worry how the family would be taken care of, because when the moon is good, they have work. When there is no issues with the moon, there is no work. Especially a freelance person like him. If he's in the temple, it's a different matter because devotees come all the time. But a freelance person like him, on days, there's sometimes you just stay home because nobody's calling you to come and offer a puja. So through our Shri Muktanand Sanskrit Mahavidyalaya and many other vidyalayas around India, we try in wanting to continue this, what I would call vibrational work. We had a visitor this afternoon from Manhattan, and she told me, can you come to Manhattan, because we need these vibrations in Manhattan. The city is good, the city has its own energy, but still we need this. And she was sharing with us that from the 85th Street to I think 110th Street, somewhere in there, she said, there used to be a, I want to say something with American Indians. And she says there somewhere is a plate posted there. And as the city got developed, as it became modern, these people were removed from there. The cemeteries were removed, their ceremonial things were removed. And she said, living there, I only found out a few days after I moved there that this is where this was. And she said, maybe destiny brought me there because it's a very high energy place. And I said, well, Baba Muktananda's ashram is also there on 86th Street. And she said, and there are other spiritual things also. So all I want to say is that as we become modern and move away from all these things that don't make sense to our logical, rational mind, and I want to make that clear, to our logical, rational mind, none of this makes sense. Because there is no way that we can explain logically or rationally to you unless you connect to a much deeper place within yourself. Because you have to go to that place of vibration within yourself, and then you will understand what this puja does, what the yagna does, what the homa does, what these priests do when they sing the Vedic mantras. So it has been my direct experience of living at Shanti Mandir Magod since it was started, and then especially since 2005, when we've had students like Prabal and Dipanshu and others who've been living there and chanting the Vedic mantras. It begins in the morning around 5 a.m., goes throughout the morning, and then again in the afternoon, again in the evening, and in between that they are studying, so we hear it also. So that vibration of the mantra is very powerful, is very strong. So for those who take this entire practice seriously, you'll see the shift in that individual
in the stillness, in the steadiness, in the commitment, in the dedication that it brings into their life, and their own shraddha, their own faith in the process. If the person doesn't believe it himself, or the people, even the devotee, disciple, whoever doesn't believe it, does it because it needs to be done, it doesn't bear that much fruit. But when the individual himself or herself believes in it, then these pujas and mantras have a wonderful effect. So we are grateful to Kailash Nathanji, then Ramchandra in Florida, then Shekhar, I don't know where he is now. Michigan, back in Michigan. That's Ramchandra's brother-in-law. Ramchandra is his brother-in-law, and Shekhar is Ramchandra's brother-in-law. All three were studying in the same school down in Tamil Nadu. Delhi mein. So then Delhi, they all lived together as young men, and Kailash Nath wondered who would give him a wife. So Ramchandra told him, I'll give you my sister. And then Ramchandra got, and they're all three from 3 different states. We have 5 states now in South India. Kailash Nathanji is from Tamil Nadu. Ramchandra Bhatt is from Puttur, Karnataka. And Shekhar is from Andhra Pradesh. And they were all from the Brahmin tradition. And they've all given their sisters as wives to the other. And so they all are friends. And they continue to be friends. And the wives are friends because the husbands are friends. Correct? So they all, I've seen them all together, and they all get along well, and they've all learned each other's languages. And communal harmony, when we talk about that, today, we are things that this matters and that matters and that matters. And that's why when I tell that we have to begin, when we begin, we make a difference in society. We cannot just think that the politician, the businessman is going to do. We have to make sure that we keep doing these kinds of things to keep that energy going. So tomorrow is our actually our last day really, for the Chandi part in the morning, and then again Lalita in the evening, and Saraswati Puja in the afternoon. So I heard that the Lakshmi Puja was wonderful this afternoon. I don't know how many finally ended up. The room was full, and hopefully Goddess Lakshmi bestows abundance upon us in our life. But then if you've done the Lakshmi Puja today, you must do the Saraswati Puja tomorrow, because Saraswati will give you wisdom. Because without wisdom, Lakshmi will not stay. There's a whole story, I'll have to find it somewhere, that Saraswati stays in a home. And when Saraswati stays in the home, then Lakshmi and Durga and all the other goddesses say, we will stay. And when the host asked why you want to stay, they said, because when Saraswati stays, we stay with her. So wisdom, knowledge is important. So in our whole setup, actually, we have Mahakali, Durga, who removes all of the negativity. We have Mahalakshmi, which brings abundance from within, and Saraswati, who bestows wisdom on what to do in a wise way, in a wise manner in life. So we conclude our evening here, I think, and we'll call it a good night. So Kailash Nath, I think, will have a bite to eat. His friends from Kendall Park also. And so we'll put prasad out there. I don't know, it looks interesting. It looks like sabudana vada, but I think it's coconut macaroons. I don't know. Okay. Oh, Anzac cookies, okay. So they're Australia and New Zealand cookies. They come from Australia or New Zealand, both, right? Excellent cookies made by a New Zealander herself. So they should taste like they should taste. So we'll put them back on the chair by the office. So please help us have darshan. Please have a cookie. Take it home with you. Sleep on the cookie. And for those who come to Hatha Yoga, we'll see you at Hatha Yoga at 5:30 for some more twisting. Twisting out the cookie. And for those who go to the temple will be there. And then we'll meet again here at 9 o'clock. Okay. And tomorrow, for those of you who know, it's Nirguna's birthday.
She doesn't like to be wished. She will be 89 years old, and so she's a German, diehard. She's told Devyani that this is her last year upon this earth. That's what somebody told her many years ago. So, बिल्कुल अच्छा है, लेकिन ऊपर है ऊपर, कौन निर्गुणा, निर्गुणा तो ऊपर है, ऊपर मतलब उधर ऊपर नहीं, German इधर है घर में. Kailas Nada is asking where is she. I said she's up there. So Devani made it clear, up there doesn't mean up there, up in the backfield, in the house. We didn't see her today because I guess she was under the weather a little bit. She had a friend visiting. So these kinds of things happen. We hope and pray that she will come down. She'll be all dressed. Just smile. Don't say anything if you don't know her, because we Librans don't like too much celebration, but we quietly celebrate. So, Sadgurunath Maharaj ki jai.